प्रार्थना येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। विषयः अपूर्वपदाद् अन्यतरस्यां यड्ढगण्यौ इति सूत्रं चलति। तर्हि तत्र वयं ह्यः आरब्धवन्तः। तत्र उक्तवान् किञ्चित् वयं दलप्रयोजनपर्यन्तम् उक्त्वा वयं स्थगितवन्तः। अन्य सर्वम् अभवत्। अपूर्वपदात् अर्थात् यस्य कुलशब्दाद् यदि पूर्वपदे किमपि नास्ति, पूर्वपदं पूर्वं पदं नास्ति चेत् इति उक्तम्। अपूर्वपदात् इति उक्तम्। अपूर्व इति वदति चेदपि कार्यं चलति स्म। तत्र किम् उक्तम्? अपूर्वपदाद् इति उक्तम्। अपूर्वाद् अन्यतरस्याम् इति वदति चेदपि सः तत् कार्यं तु सिद्ध्यति। अर्थात् अपूर्व किमपि पूर्वं नास्ति तादृशकुलशब्दात् इत्यर्थः। परन्तु आचार्यः अत्र अपूर्वपदाद् इति प्रयोगं कृतवान्। तर्हि तत्र पदग्रहणं किम् इति प्रश्नः दलप्रयोजनं। सामान्यतः सूत्रार्थः किम् अभवत्? अपूर्वपदात् कुलशब्दात् अपूर्वपदात् कुलशब्दात् किं भवति इति उक्तं। तत्र अनेन सूत्रेण किं यत् प्रत्ययः अथवा ठगन्य प्रत्ययः इति विकल्पेन उक्तम्। पूर्वं तु ख प्रत्ययः तु पूर्वं प्राप्तः अस्ति पूर्वसूत्रेण। कुलात् खः इति सूत्रेण ख प्रत्ययः तु प्राप्तः अस्ति। तर्हि एवं प्रत्ययत्रयं भवति तस्मात् शब्दात्। तर्हि तस्य पूर्वपदरहित इत्यर्थे पूर्वपदरहित कुलशब्दात् अपत्यार्थे इति तस्य आशयः। तर्हि पूर्वपद इति किमर्थम्? अपूर्व इति पर्याप्तम्। अर्थात् किमपि पूर्वं नास्ति तादृश इति। तर्हि पदग्रहणस्य प्रयोजनम् उच्यते। तत्र यदा अपूर्व इति केवलं स्थापयति चेत् कुलशब्दात् पूर्वं यदि किमपि भवति तर्हि तत्र पुनः यत् प्रत्ययः वा ठकञ्प्रत्ययः वा न भवति इति अर्थः सिद्ध्यति। पदशब्दस्य ग्रहणस्य अपेक्षा नास्ति। तथापि आचार्यस्य पदग्रहणस्य आशयः किमस्ति इत्युक्ते तदर्थम् आचार्यः एकं प्रत्युदाहरणं दर्शितवान्, बहुकुल्यः इति। बहुकुल्यः इत्यत्र बहु इति यद् दृश्यते तत्र पश्यतु। बहुकुल्यः इत्यत्र किं तत्र दृश्यते? बहुकुल्यः इति पदमिव दृश्यते। तर्हि अपूर्वपदस्य इति उक्तं, तर्हि पुनः कथम् एवम् अत्र प्रयोगः ठक् प्रत्ययः एतत् सर्वं कथम् आगतम् इति प्रश्नः। तर्हि तत्रैव अस्ति, तस्य विवरणं करणीयमस्ति। बहुशब्दः वस्तुतः तत् पदं नास्ति। बहुशब्दः तद् कुत्रचित् कुलशब्द कुत्रचित् प्रत्ययाः पूर्वमपि भवन्ति। तर्हि तस्य उदाहरणमस्ति एतत्। अर्थात् तत्र यद् बहु इति दृश्यते तत्तु किमस्ति? बहुच् इति प्रत्ययः अस्ति। बहुच् इति प्रत्ययः अस्ति। बहुच् इति प्रत्ययः अस्ति। तत् बहुच् इति प्रत्ययः भवति इति कृत्वा पदं नास्ति। तत् यदि अपूर्व इति केवलं वदति चेत् पदं वा प्रत्ययो वा किमपि वा न भवति चेदेव एतद् भवति स्म। अर्थात् प्रत्ययौ
इदानीम् अपूर्वपद इति ग्रहणेन यत् पदं नास्ति तत्र अन्यत् किमपि भवति, अर्थात् प्रत्ययः वा अन्य उपसर्गः वा यत् किमपि भवति, तत्र तु किं भवति, तत्र तु एतौ प्रत्ययौ भवतः इति तस्य आशयः। तेन तत्र पश्यतु बहुकुल्यच्, तत्र विभाषासुपः इति मनोरमां पश्यतु, विभाषासुपः इति सूत्रमस्ति। विभाषासुपः इत्यस्य आधारेण इति बहुच् प्रत्ययः न पदम् इति अस्ति, अर्थात् अयं प्रत्ययः अस्ति बहुच् इति, तत् पदं नास्ति। पूर्वपदम् इति आचार्यः उक्तवान्, यदि पदं पूर्वम् अस्ति चेत् एतौ द्वौ न भवतः प्रत्ययौ, परन्तु प्रत्ययः भवति चेत् भवति, तेन कारणेन अत्र एतद् भवति। अतः पूर्वपदरहितत्वात् बहुकुल्ये इत्यत्र इदानीं किं पूर्वपदं नास्ति, पूर्वप्रत्ययः अस्ति परन्तु पूर्वपदं नास्ति, पूर्वपदं नास्ति इति कृत्वा अतः पूर्वपदरहितत्वात् यट्ठकञ्खा भवन्त्येव, यट्ठकञ्खाः भवन्त्येव इत्यर्थः। अर्थात् त्रयः अपि प्रत्ययाः तत्र भवितुम् अर्हन्ति। किं किमस्ति, यत् अपि भवति, ठगञ् अपि भवति, अनन्तरं ख प्रत्ययः अपि भवति। तेन एते यदा कुल्यः, कौलेयकः, कुलीनः इव, अत्रापि बहुकुल्यः, बहुकौलेयकः, बहुकुलेयकः इति लिखित, बाहुकुलेयकः इति लिखितमस्ति, बाहुकुलेयकः, तत्र आदिवृद्धि, तत्र बा इत्यत्र आदिवृद्धि भवति। अनन्तरं बहुकुलीनः इति, यदा यत् प्रत्यये बहुकुल्यः, ठगञ् प्रत्यये बाहुकुलेयकः, ख प्रत्यये बहुकुलीनः इति पूर्वं यथा कृतं, पूर्वतन प्रक्रियाः भवन्तः स्मरन्तु तावदेव। एतदेव अस्ति, तत्र एतस्य विवरणं करणीयमासीत्, तद् अभवत्। इदानीं वयम् अग्रे गन्तुं शक्नुमः। अग्रिमं सूत्रं महाकुलादान्यखञौ इति अग्रिमं सूत्रं, महाकुलादान्यखञौ इति। तत्र प्रत्ययद्वयं विधीयते। अन्य प्रत्ययः महाकुलाद् अन्य खञ् इति प्रत्ययद्वयं विधीयते, महाकुलादन्यखञौ इति। तत्र अन्यतरस्याम् इति अनुवर्तते, तस्यापत्यम् इति अनुवर्तते, अन्यतरस्याम् अनुवृत्ति अस्ति तत्र। अनन्तरं वैकल्पिकमस्ति, अन्यखञ् भवति विकल्पेन इत्युक्तं, तर्हि तत्र इतोपि भवति पक्षे खः भवति, अर्थात् अत्र महाकुलादन्यखञौ इति महाकुल इति प्रातिपदिकात् अन्यप्रत्ययः खञ् प्रत्ययः च विकल्पेन भवति। तर्हि पक्षे पूर्वमेव उक्तमस्ति कुलात् खः इति सूत्रात् ख प्रत्ययः अपि अत्र भवति। पक्षे खः, तेन रूपत्रयं माहाकुलः, माहाकुलीनः, महाकुलीनः इति रूपत्रयं। तत्र अन्यप्रत्ययः भवति इति प्रथमम्, अन्यप्रत्ययः। महाकुलस्य अपत्यम् इत्यर्थः, महाकुलस्य अपत्यम् इत्यर्थे, महाकुलस्य अपत्यम् इत्यर्थे महाकुलशब्दात् प्रथमं किं भवति, अन्यप्रत्ययं स्वीकुर्मः, प्रथमम् अन्यप्रत्ययं स्वीकुर्मः। अन्यप्रत्ययं स्वीकुर्मः, तर्हि महाकुल
अ महाकुल अ महाकुल अ इति भवति तदनन्तरं पुनः किं भवति आदिवृद्धि महाकुल अ यस्यति च इति अकारलोपः महाकुल अ महाकुल इति प्रथमं रूपम् तदनन्तरं महाकुलीनः इति खञ्प्रत्ययान्तः खञ्प्रत्ययान्तः तत्र आदिवृद्धिः अस्ति खञ्प्रत्ययः अनन्तरं कप्रत्ययः एतयोः द्वयोः मध्ये भेदः नाम खञ्प्रत्ययः भवति चेत् आदिवृद्धिः भवति खप्रत्ययः भवति चेत् आदिवृद्धिः नास्ति इति भेदः कारणं ञित् भवति अन्य कोऽपि भेदः नास्ति एकत्र महाकुलीनः भवति एकं तु महाकुलीनः भवति किमर्थं खस् ख इत्यस्य स्थाने ईनादेशः इति उभयत्रापि समानः खञ्प्रत्ययः भवति चेदपि ईनादेशः भवति खप्रत्ययः भवति चेदपि ईनादेशः भवति भेदः कः यदि खञ्प्रत्ययः भवति चेत् ञकारः इत् अस्ति तत्र ञकारः इत् अस्ति इति कृत्वा ञित् अस्ति ञित् अस्ति इति कृत्वा तत्र आदिवृद्धिः भवति तर्हि महाकुलीन इति रूपं भवति महाकुलीनः राइट सो द सेकंड द्वितीयं रूपं पश्यामः महाकुलस्य अपत्यमित्यर्थे खञ् प्रत्ययः महाकुल खञ् महाकुल खञ् खञ् प्रत्ययः महाकुल खञ् महाकुल खञ् इति भवति चेत् किं भवति महाकुल खञ् महाकुल ञकारः इत् खस्य स्थाने ईन तो महाकुल ईन यस्य आदिवृद्धि महाकुल ईन यस्य इति सूत्रेण अकारलोपः तर्हि महाकुल ईन महाकुलीन महाकुलीन इति भवति महाकुलीन इति शब्दः भवति इति तत्र महाकुलीन इति भवति अन्यत्र तु किं पश्यतु इदानीं तृतीयं रूपं पश्यामः महाकुल ख महाकुल ख तत्र आदिवृद्धिः नास्ति तत्र ञित्वा नित्वा कित्वा नास्ति इति कृत्वा आदिवृद्धिः नास्ति सो महाकुल ईन यस्यति च इति अकारलोपः महाकुलीनः इति रूपम् एवं तत्र रूपत्रयं भवति अग्रे गच्छामः तत्र किमपि अधिकं वक्तव्यं नास्ति दुष्कुलाढक् इति अग्रिमं सूत्रम् दुष्कुलाढक् दुष्कुलाढक् किमस्ति स्पष्टः अस्ति सूत्रार्थः तु स्पष्टः अस्ति तत्र किं भवति ठक् प्रत्ययः भवति पूर्ववत् पक्षे खः अर्थवैकल्पिकमस्ति दुष्कुलाढक् इत्यत्र अन्यतरस्याम् इति अस्ति अन्यतरस्याम् इति अनुवर्तते तस्य आपत्यम् इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वम् अधिकारः तर्हि अर्थः कः भवति तस्य अन्यतरस्य ग्रहणं तु अनुवृत्तेः इति भावः मनोरमा पूर्ववत् पक्षे खः इत्यर्थः सो दुष्कुलशब्दात् अपत्यार्थे दुष्कुल प्रातिपदिकात् अपत्यार्थे विकल्पेन प्रत्ययः स्यात् इति सूत्रार्थः भवति दुष्कुल इति प्रातिपदिकात् अपत्ये अर्थे विकल्पेन
ठक् प्रत्ययः स्यात् ढ ढ भवति चेत् ढ प्रत्ययस्य पुनः ए आदेशः भवति एय ढ प्रत्ययस्य ए आदेशः कित् अस्ति इति कृत्वा आदिवृद्धिरपि भवति तर्हि कथं भवति रूपं दुष्कुलस्य अपत्यम् हीनकुले जातः इत्यर्थः दुष्कुलस्य अपत्यम् हीनकुले जातः इत्यर्थे दुष्कुलस्य अपत्यम् इति दुष्कुलशब्दः दुष्कुलशब्दात् ढ प्रत्ययः ढ प्रत्ययस्य एय आदेशः ककारः इत् कित् किति च इति आदिवृद्धि सो दौष्कुल एय दौष्कुल एय दौष्कुल एय यस्य च इति अकारलोपः दौष्कुल एय दौष्कुलेय दौष्कुलेय इति रूपं भवति ख प्रत्ययः भवति विकल्पेन ख प्रत्ययः भवति चेत् दुष्कुल ख ईन आदेशः भवति दुष्कुल ईन यस्य च अकारलोपे दुष्कुलीनः इति रूपं भवति इति रूपद्वयं दुष्कुलीनः इति पूर्वं बहुवारं कृतम् अस्माभिः ख प्रत्ययः ईन आदेशः दुष्कुल ईन दुष्कुलीनः तो दुष्कुलस्य अपत्यम् इत्यस्य शब्दद्वयं किं किम् एकं तु दौष्कुलेयः अपरं तु दुष्कुलीनः इति रूपद्वयं भवति अग्रिमं सूत्रमस्ति स्वसुच्छः इति सूत्रम् अग्रिमं सूत्रं स्वसुच्छः स्वसुच्छः स्वसुः छ स्वसा स्वसा इति भगिनी इत्यर्थे स्वसुशब्दः स्वसुशब्दात् अपत्यार्थे छ प्रत्ययः भवति स्वसुशब्दात् अपत्यार्थे छ प्रत्ययः भवति छ प्रत्ययस्य स्थाने ईय आदेशः भवति आयनेयि नियति सूत्रं स्मरति यदा भगिन्याः अपत्यम् अथवा स्वसुः अपत्यं स्वसुः अपत्यम् इत्यर्थे स्वश्रीयः इति रूपम् स्वश्रीयः इत्युक्ते भगिन्याः अपत्यं पुमान् स्वश्रीयः स्वसुः अपत्यं पुमान् इति स्वश्रीयः स्वस्र प्लस स्वस्र शब्दात् स्वसुच्छः इति सूत्रेण छ प्रत्ययः तर्हि स्वस्र छ स्वस्र छ स्वस्र छ छ प्रत्ययस्य ईय आदेशः स्वस्र ईय ऋकारान्तशब्दः स्वस्र ईय अच् परे तर्हि इको यणचि इति सूत्रेण यणादेशः स्वस्र ऋकारस्य स्थाने रेफः तर्हि स्वस्र ईय स्वस्रीय इति रूपं भवति स्वस्रीय यणादेशे स्वस्रीयः इति रूपं सुप्रत्यये प्रातिपदिके विसर्गे सुप्रत्यये विसर्गे स्वस्रीयः इति रूपं स्वस्रीयः प्रथमा एकवचने सुप्रत्यये ऋतु विसर्गे स्वस्रीयः इति भ्रातुर्व्यच्छ इति सूत्रम् भ्रातुर्व्यच्छ भ्रातुः व्यत् च इति पदच्छेदः भ्रातुः व्यत् च तत्र व्यत् इति तकारः तित्स्वरितम् इति स्वरार्थः इति बुद्ध्यम् इति मनोरमा व्यत् प्रत्यये तकारः अस्ति इत् इत् भवति तकारः व्यत् तकारः इत् भवति तद् तित्स्वरितम् इति स्वरार्थम् इति बोध्यम् तत्र स्वरविधानार्थं तत्र
चकारः इति इत्संज्ञकवर्णः तत्र योजितः इति आचार्यस्य मतम्। तर्हि भ्रातृशब्दः च इति अस्ति, व्यत् प्रत्ययः भवति इति चकारग्रहणम् अस्ति सूत्रे। चकारग्रहणेन पूर्वसूत्रात् छ इत्यपि भवति अत्र। इति भ्रातुः व्यत् च इति चकारग्रहणेन तत्र पूर्व छ प्रत्ययः अपि भवति इति आशयः। इत्युक्ते भ्रातृशब्दात् अपत्यार्थे किं किं भवति, व्यत् प्रत्ययः अपि भवति, छ प्रत्ययः अपि भवति इत्यर्थः। तेन रूपद्वयम्, एकं तु भ्रातुः अपत्यम् इत्यर्थे भ्रातृव्यः, भ्रात्रीयः इति रूपद्वयमस्ति। भ्रातृव्यः इति रूपं तु वयं जानीमः, भ्रातृव्यः, पितृव्यः, मातृव्यः इत्यादि शब्दान् वयं जानीमः, परन्तु भ्रात्रीयः इति शब्दः किञ्चित् कश्चन भिन्नः शब्दः अस्ति। सो अणो अपवादः इति उक्तम्, अणः अपवादः। अणः अपवादः। सो कथं रूपं भवति, भ्रातृशब्दः, भ्रातृशब्दात् भ्रातृव्यश्च इति सूत्रेण व्यत् प्रत्ययः, तकारस्य इत्संज्ञालोपः, भ्रातृव्य, भ्रातृव्य, तत्र अधिकप्रक्रिया नास्ति। भ्रातृशब्दः, भ्रातृशब्दात् व्यत् व्या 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 भवति, व्या भवति चेत् भ्रातृव्या, भ्रातृव्या, भ्रातृव्य, भ्रातृव्य इति रूपं भवति। अस्तु, भ्रात्रीयः इति रूपम्, अपरं रूपं। छ प्रत्ययः भवति चेत् भ्रातृशब्दः, भ्रातृशब्दात् छ प्रत्ययः, छ प्रत्ययस्य स्थाने ईय आदेशः, सो भ्रातृ ईय, इको यणचीति अनादेशे, इको यणचीति अनादेशे भ्रातृव्य इति रूपम्, क्षम्यतां, भ्रात्रीय इति रूपम्, भ्रात्रीय। भ्रात्रीयः इति प्रातिपदिकं, भ्रात्रीय इति प्रातिपदिकं, तत्र पुनः प्रथम एकवचने सुप्रत्यये विसर्गे भ्रात्रीयः इति रूपम्। व्यन् सपत्ने इति अस्ति अग्रिमं सूत्रम्, व्यन् सपत्ने इति सूत्रम्। यत्र भ्रातृव्य इति शब्दः, भ्रातुः प्रत्ययमित्यर्थे शत्रुवाचं भवति। भ्रातृव्यः शत्रुः इत्यपि एकः प्रयोगः अस्ति। भ्रातृव्यशब्दस्य शत्रुः इति प्रयोगः अस्ति। विशेषतया मीमांसाशास्त्रे अर्थसङ्ग्रहे वा कुत्रचित् स्मृतिग्रन्थेषु कुत्रचित् भ्रातृव्यशब्दस्य शत्रुः इत्यर्थेपि प्रयोगः अस्ति। यदा श्येनयागः इति कश्चन यागः, तस्य किमर्थं श्येनयागः इति प्रश्नः। तर्हि श्येनयागस्य नाम सः भ्रातृव्यान् नाशयति इति श्येनयागः। श्येनपक्षीव गत्वा एतान् नाशयति इति अर्थसङ्ग्रहे यज्ञप्रयोजनसन्दर्भे तत्र प्रतिपादितमस्ति। मीमांसाशास्त्रे अस्ति भ्रातृव्यशब्दस्य प्रयोगः अस्ति। अत्र श्येनयागस्य इत्यादि विवरणं यत्र करोति तत्र भ्रातृव्यशब्दस्य अस्ति। भ्रातृव्यशब्दः कस्मिन् अर्थे प्रयुज्यते इति शत्रुः इत्यर्थे प्रयुज्यते इति तत्र तस्य प्रक्रिया दर्शयति। तदर्थं व्यन् सपत्नी इति अस्ति। सपत्नो नाम शत्रुः इत्यर्थः। सपत्नशब्दस्य अर्थः अस्ति शत्रुः। सपत्नी इत्यर्थे शत्रौ वाच्ये इत्यर्थः। शत्रु इति अर्थे वाच्ये, तदर्थमेव सपत्नी इति शब्दः। वस्तुतः सपत्नी इति शब्दः अस्ति। सपत्नी इति शब्दस्य उपचारेण
तत्र पुल्लिङ्गे प्रयोगः अस्ति सपत्नः इति। सपत्नी वस्तुतः सपत्नी इति वस्तुतः दुःखकरी अस्ति। यदि कस्यापि वा भवतु तत्र सपत्नीकत्वम् इति वस्तुतः दुःखम् अस्ति, अर्थात् तद् सर्वदा कलहकारणं भवति। एवमपि तेन कारणेन लक्षणया तत्र सपत्नः इति शब्दः। सोऽपि सर्वम् अहं कपोलकल्पनया न वदामि, मनोरमायाम् अस्ति सर्वम्, मनोरमां दर्शयामि। तत्र पश्यतु, हिंसकत्वात् अपत्य तत्र पश्यतु कुत्रचित् अस्ति, मनोरमायां वा कुत्रापि पठितवान् अहम्। अस्तु, ननु पाप्मना भ्रातृव्येण पाप्मनो अपत्यत्वाभावादित पाप्मना भ्रातृव्येण इति तु उपचारादिति हिंसकत्वगुणयोगात् लाक्षणिक इत्यर्थः इति। तर्हि एवं सपत्नशब्दः किमस्ति, हिंसकत्वमस्ति इति। यदा यदा सपत्नीनां मध्ये यदा हिंसकत्वं भवति तद्वत् तत्रापि सपत्नशब्दः अपि हिंसकत्वे प्रयुज्यते। सो किं भवति, सपत्नः इत्युक्ते शत्रुः इत्यर्थः। अत्र भ्रातृणा सह कोऽपि तथा सम्बन्धः नास्ति। भ्रातृव्यः इति शत्रुः इत्यर्थः। सो भ्रातुः व्यन् स्यात् अपत्ये। व्यन् भ्रातुः, भ्रातृशब्दात् किं भवति, व्यन् प्रत्ययः। व्यन् इति प्रत्ययः शत्रु इत्यर्थे प्रयुज्यते। तत्र भ्रातुः अपत्यम् इत्यर्थः नास्ति। शत्रु भ्रातृव्यः कथं शत्रु भवति इति कश्चन भिन्नः विषयः। एनिवे भ्रातृव्यशब्दः एवं रूढ्या एवम् उपचारादि प्रकृतिप्रत्ययसमुदायेन शत्रुवाच्ये। पश्यतु, प्रकृतिप्रत्ययसमुदायेन, तत्र केवलं प्रत्ययः नास्ति, प्रत्ययः इति नास्ति, समुदायः अस्ति। भ्रातृव्य इति समुदायः शत्रु इत्यर्थे प्रयुज्यते। अन्यथा किं भवति, भ्रातुः पुत्रः शत्रुः इति भवति। व्यन् इति प्रत्ययः शत्रुः इत्यर्थे। तर्हि एतस्य आशयः किं, भ्रातुः पुत्रः शत्रुः वा? तथा नास्ति। भ्रातृव्य इति शब्दस्य अर्थः एव शत्रुः इति। तदेव प्रकृतिप्रत्ययसमुदायेन शत्रुवाच्ये इति। तत्र प्रकृतेः अर्थः भ्राता, प्रत्ययस्य अर्थः शत्रुः इति। तर्हि भ्रातुः अपत्यम् इत्युक्ते कः अर्थः भवति? भ्रातुः अपत्यं शत्रुः इति भवति? तथा नास्ति सर्वदा। सो तस्य आशयः एवमस्ति, प्रकृतिप्रत्ययसमुदायेन शत्रुवाच्ये इति अस्ति। पूर्णशब्दस्य अर्थः शत्रुः इति अस्ति। भ्रातृव्यः शत्रुः। तर्हि अत्र भ्रातृशब्दः व्यन् प्रत्ययः नकारः इत्संज्ञकः भ्रातृव्यः इति भवति। सपत्नशब्दः लक्षणावश्यः अत्र पुल्लिङ्गे प्रयुक्तः। वस्तुतः सपत्नी इति शब्दः स्त्रीलिङ्गशब्दः। नित्यं सपत्न्यादिषु इति प्रयोगः सूत्रमस्ति। नित्यं सपत्न्यादिषु इति सूत्रमस्ति। तेन स्त्रीलिङ्गे एव व्युत्पादितः शब्दः सपत्नी इति शब्दः। तस्य पुल्लिङ्गः न भवति, परन्तु अत्र लक्षणया लाक्षणिकरूपेण तस्य प्रयोगः कृतः। यदा सपत्नी इव यः शत्रुरपि दुःखदायी भवति इति सपत्नशब्दः लक्षणया एतस्य भाष्यसम्मतमस्ति। यथैव हि सपत्नी दुःखहेतुः तथा शत्रुरपि इति महाभाष्ये अस्ति तत्। यथैव हि सपत्नी दुःखहेतुः तथा शत्रुरपि इति महाभाष्यं। यः
सपत्नी इव सपत्नः स उच्यते। यः सपत्नी इव सपत्नः सः उच्यते इति काशिकायाः न्यासटीका। पुनः एतेन इदं व्यज्यते यदत्र शत्रुपर्यायः सपत्नशब्दः शब्दान्तरम् अव्युत्पन्नमेव। अर्थात् अयं शब्दः अव्युत्पन्नः प्रातिपदिकः, अव्युत्पन्नः शब्दः, शब्दान्तरमस्ति परन्तु अयम् अव्युत्पन्नः शब्दः, सपत्नः इति अव्युत्पन्नः शब्दः। अत एव सपत्नी शब्दात् अपरे अकारम् इव अर्थे निपातयन्ति इति काशिकायाम् उक्तं। तत्र अकारं निपातयन्ति। सपत्नी शब्दात् इकारस्य स्थाने अकारस्य निपातनं भवति इति काशिका ग्रन्थे प्रतिपादितः। तेन अयं शब्दः अव्युत्पन्नः शब्दः। एतस्य प्रकृतिप्रत्ययविभागः तु न भवति। कस्य? सपत्न शब्दस्य। निपातितः शब्दः, अव्युत्पन्नः शब्दः इति तत्र सपत्न इति शब्दस्य विवरणं दत्तं मया। पुनः तत्र पाप्मना भ्रातृव्येण इति तु उपचारात् इति एकं पदम्। पाप्मना भ्रातृव्येण इति अस्ति। तत्र कथमस्ति? पाप्मना इत्युक्ते कः अर्थः? तत्र प्राप्मना भ्रातृव्येण इत्युक्ते पाप्मना इति अर्थस्य पापस्वरूपः इति अर्थः। पाप्मन् इति, पाप्मना इति पापस्वरूपः भ्रातृव्यः इत्यर्थः। पाप्मना भ्रातृव्यः पापवाचक अर्थं दर्शयितुं तत्र पाप्मन् इति शब्दस्य प्रयोगं कृतवान्। पाप्मन् शब्दस्य पुल्लिङ्गे प्रयोगं कृतवान्। अन्यथा पाप्मन् इति शब्दः, पाप्म इति शब्दः नपुंसकलिङ्गशब्दः। पाप शब्दः तत्र पाप्म इति अर्थे पापशब्दः। पश्यतु तत्र किमस्ति? भ्रातुः पुत्रः पापः कथं भवितुम् अर्हति? तत्र अर्थसम्बन्धः न दृश्यते। भ्रातुः पुत्रः कथं शत्रु पापः कथं भवति इति प्रश्नः। पापी तो हो सकता है, पापी तो भवितुम् अर्हति, परन्तु स भ्रातृव्यः पापः कथं भवति? पापः भिन्नः, पापी भिन्नः। पापं यः करोति सः पापी, परन्तु भ्रातुः पुत्रः पापः कथं भवति इति प्रश्नः। तर्हि तर्हि कथं पाप्मना भ्रातृव्येण इति प्रयोगः अभवत् इति प्रश्नः। तर्हि तस्य उत्तरमस्ति एतद्, तत्र पापरूपी धर्मः आरोपितः अस्ति तस्मिन्, तदेव उपचाराद् इति। उपचाराद् इत्युक्ते तस्मिन् पापरूपः धर्मः आरोपितः। यदा वयं गौर्वाहीकः इत्यादिकं वदामः न, यदा गौर्वाहीकः इति वयं वदामः, वाहीकदेशे ये सन्ति ते बैल्, वयम् इदानीं वदामः न, तो गाढवा आहे इति वदामः। तर्हि किं चतुर्षु पादेषु चलति वा? न चलति। तर्हि सः गर्दभः इति वयं वदामः। तर्हि तस्य पुच्छः भवति वा? तस्य चत्वारः पादाः भवन्ति वा? न, तद् आरोपित तद्भावः। यदा तत्र मन्दता, किञ्चित् आलस्यम् इत्यादिकं ये भवन्ति ते सर्वे वस्तुतः किं वदामः? गर्दभाः इत्युच्यते। गौरवाहीकः इति प्रयोगः। बैल भी ऐसे भी प्रयोग करते हैं, अरे वो बैल है, कोई काम का नहीं है, ऐसे बोलते। तर्हि किं बैल इत्युक्ते तस्य पुच्छः अस्ति वा? तस्य चत्वारः पादाः सन्ति वा? तत्र शृङ्गौ स्तः वा? किमपि नास्ति। तत्सर्वम् आरोपः एवं तद्धर्म आरोपः, तत्र वर्तमान गुणानाम् आरोपः इत्यर्थः। तदेव उपचारः इति उच्यते। उपचारादिति तत्र तदेव किमस्ति? भ्रातृव्य पाप्मना इत्यस्य